ओम ऋषी बाबानगर चिंतामणी पाषाणातितंकराय मनोकामना सिद्धी धरणेंद्र पद्मावती सहिताय नमः। अत श्री जिनसेनाचार्य कृत जिनसहस्रनाम स्तोत्र 9 अध्याय। त्रिकालदर्शी लोकेशो लोकधाता दृढरतः सर्वलोकातिगः पूज्यः सर्वलोकैकसारथिः पुराणपुरुषः पूर्वः कृतपुराङ्गविस्तरः आदिदेवः पुराणाद्यः पुरो देवोदिदेवताः युगमुख्यो युगज्येष्ठो युगादिस्थितिदेशकः कल्याणवर्णः कल्याणः कल्याणलक्षणः कल्याणः प्रकृतिदीप्तः कल्याणात्मा विकल्मषः विकलङ्कः कलातीतः कलिलग्नः कलाधरः देवदेवो जगन्नाथो जगद्बन्धु जगद्विभुः जगदितेशी लोकज्ञः सर्वगो जगदग्रजः चराचर घूर्गोप्यो गूढात्मा गूढगोचरः सद्यो जातः प्रकाशात्मा ज्वलज्वलनसप्रभः आदित्यवर्णो भर्माभः सुप्रभः कनकप्रभः सुवर्णवर्णो रुक्माभः सूर्यकोटिसमप्रभः तपनीय निभस्तुङ्गो बालार्को बोनलप्रभः सन्ध्याभ्रबभ्रुहेमाभ स्तप्तचामिकरच्चविः निष्टप्तकनकच्चाय कनकत्काञ्चनसन्निभः हिरण्यवर्णः स्वर्णाभः शातकुम्भनिभप्रभः दुम्नाभः जातरूपाभो तप्तजाम्बुनदितिः सुधौत कलधौत श्री प्रदीप्तो हाटकदितिः शिष्टेष्टः पुष्टिदः पुष्टः स्पष्टः स्पष्टाक्षरक्षमः शत्रुघ्नो प्रतिमोघो मोघः प्रशास्ता शासिता स्वभुः शान्तिनिष्ठो मुनिज्येष्ठः शिवतातिः शिवप्रदः शान्तिदः शान्तिकृशान्ति कान्तिमान् कामितप्रदः श्रेयो निधिर्दिष्टान् प्रतिष्ठः प्रतिष्ठितः सुस्थितः स्थावरः स्थाणुः प्रतियान् प्रतितः पृथुः इति त्रिकालदर्शादि शतम्। ಎಲ್ಲರೂ ಲೈಕ್ ಮಾಡಿ, ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ.